धन्वने बाहुभ्यामिति नमो नमस्ते ते नमः याते ते याते शिवतमा शिवतमे शिवतमा शिवतमेति शिवात्मा बभूवते ते बभूवते धनुस्ते ते धनुरिति धनुः शरव्या शिवा शरव्या शरव्याया तवतया रुद्रणो नो रुद्रेति मृडया रुद्रदे रुद्रा रुद्र शिवा तनो शिवा तनो घोरा पापकाशिन्य घोरा पापकाशिनी दयानो नस्तया शन्तमया तनुवा शन्तमया शन्तमया हस्ते गिरिशन्त हस्ते अस्तवे विभर्ष्यस्तवे शिवाङ्गिरित्र शिवाकुं शिवाङ्गिरित्र कुरु मा कुरु मा पुरुषं जगत् वचसा शिवेन वचसा सर्वन्नो न सर्वमिति जगत् यक्ष्मगो सुमना यक्ष्मगो सुमना प्रथमो दैव्यः सर्वागश्चत सर्वान् सर्वान् जम्भयन् सर्वा जम्भयन् सर्वाश्च यादु धान्यश्च यादु धान्यः धान्यैति यादु धान्यः यो असावसोयः यस्ताम्रः अरुणो अरुणस्ताम्रस्ताम्रो अरुणः भद्ररुतादभद्रः सुमङ्गल बभ्रस्सुमङ्गलः मङ्गलः रुद्रा इमागो रुद्रा दिक्षभितो दिक्षश्रिता
सहस्रशः श्रुताः श्रुताः सहस्रशः सहस्रशैति सहस्राशः हेडो हेड एषा मेषा गुहेणः वसत्पति यो यो वसत्पति नीलग्रीवो नीलग्रीवो वसत्पत्यवसत्पति नीलग्रीवः वसत्पति नीलग्रीवो विलोहितो विलोहितो नीलग्रीवो नीलग्रीवो विलोहितः नीलग्रीव नीलाग्रीवः इति विलोहितः गोपा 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 अदृशन् गोपा गोपा अदृशन् गोपा इति गोपा विश्वैनमेनं विश्वा भूतानि भूतानि विश्वा विश्वा भूतानि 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 सह दृष्टो दृष्टः स दृष्टः मृडयाति दृष्टो दृष्टो मृडयाति मृडयाति नाना मृडयाति मृडयाति नः नमो नमो नीलग्रीवाय नीलग्रीवायास्मस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय सहस्राक्षाय नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय मेढुजे मेढुजे सहस्राक्षाय सहस्राक्षाय मेढुजे सहस्राक्षाय सहस्राक्षाय मेढुजे इति मेढुजे ये थो अथो ये इत्यथो ये ये अस्य सत्तानो अस्यास्य सत्तानः सत्त्वानो महन्तेभ्यस्तेभ्यो महन्तेभ्यः करमकरन्तेभ्यस्तेभ्यो करमकरन् नमः नमः मुञ्च प्रमुञ्च धन्वनो मुञ्च मुञ्च धन्वनः स्त्वं बन्धन्वनो धन्वनस्त्वम् उभयोर्भयोस्त्वं त्वमुभयो रात्रियो रात्रियोर्भयोर्भयो रात्रियो ज्याञ्ज्यामात्रियो रात्रियोर्ज्यामिदिज्यायाश्च वेदे जगते हस्ते हस्ते वेदे हस्ते कैशवैशवो हस्ते हस्तैशवः परेशवैशवः परादास्ताः परापरादा भगवस्तास्ता भगवः भगवो भगवो इति भगवः मुखा मुखा शल्यानागो शल्यानां मुखा शिवो मुखा मुखा शिवः शिव शिवो नः सुमना भव सुमना भव सुमना सुमना भव इति सोमना भवेति भव विद्यं धनुः कवर्दिनः कवर्दिनो धनुर्धनः कवर्दिनः विशल्यो विशल्यः कवर्दिनः कवर्दिनो विशल्यः बाणवान् बाणवान् विशल्यो विशल्यो बाणवान् इति विशल्यः गोमुत बाणवान् बाणवा गोमुत बाणवान् इति वैशवो अस्याशेषवः आभुराभुरिषव इषव आभुः स्याभुराभुरस्य निषङ्गतिरस्यात्यनिषङ्गतिः याते याते हेतुस्तेते हेतिः मेढुष्टम हेतुर्हेतुर्मेढुष्टम हस्ते हस्ते मेढुष्टम मेढुष्टम हस्ते मेढुष्टमेति मेढोः हस्ते बभूव बभूव हस्ते हस्ते बभूव बभूवते ते बभूव बभूवते धनुस्ते ते धनुः धनुः अस्मान् अस्मान् विश्वतो विश्वतो अस्मान् विश्वतः विश्वतस्त्वं यक्ष्मया यक्ष्मया त्वं त्वम यक्ष्मया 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 परिभुज भुज परिभुज नमस्ते ते नमो नमस्ते
नातताय धृष्टवे धृष्टवे नातताय धृष्टवे धृष्टवे नमस्ते नमः बाहुभ्यां बाहुभ्यां नमो नमः बाहुभ्यां नमः बाहुभ्यां धन्वनस्ते धन्वनः धन्वनो धन्वनो हेतिरस्मानस्मान् हेतिरस्मान् विश्वतो विश्वतो वृणक्तो विश्वतः विश्वतः अधो याथो अधोयः अस्मदार आरे अस्मदस्मन्नि हिरण्यवाहवे नमो नमो हिरण्यवाहवे हिरण्यवाहवे सेनान्ये सेनान्ये हिरण्यवाहवे हिरण्यवाहवे सेनान्ये हिरण्यवाहवे सेनान्ये दिशां दिशां सेनान्ये सेनान्ये दिशां सेनान्ये दिशां च पतये नमो नमस्पतये पतये नमः नमः वृक्षेभ्यो वृक्षेभ्यो नमो नमः वृक्षेभ्यः हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पशूनां हरिकेशेभ्यो हरिकेशेभ्यः पशूनां हरिकेशेभ्यः पशूनां पतये पतये पशूनां पशूनां पतये नमो नमस्पतये पतये नमः नमः सस्पिङ्गराय नमो नमः सस्पिङ्गराय सस्पिङ्गराय त्रिषेमते त्रिषेमते सस्पिङ्गराय सस्पिङ्गराय त्रिषेमते पथीनां पथीनां त्रिषेमते त्रिषेमते पथीनां पतये पतये पथीनां पथीनां पतये नमो नमस्पतये पतये नमः नमः वभ्रुषाय वभ्रुषाय नमो नमः वभ्रुषाय विव्याधिने विव्याधिने वभ्रुषाय वभ्रुषाय विव्याधिने विव्याधिने नानां विव्याधिने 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 नानां पतये पतये नानां पतये नमो नमस्पतये पतये नमः नमः हरिकेशाय हरिकेशाय नमो नमो हरिकेशाय हरिकेशायोपवीतिने उपवीतिने हरिकेशाय हरिकेशायोपवीतिने हरिकेशाय हरिकेशाय उपवीतिने पुष्टानां पुष्टानाम् उपवीतिने उपवीतिने पुष्टानां वैद्युपवीतिने पतये पतये पुष्टानां पुष्टानां पतये नमो नमस्पतये पतये नमः नमः भवस्य नमो नमो भवस्य भवस्य हेत्यै हेत्यै भवत्य भवत्य हेत्यै जगतां जगतां हेत्यै हेत्यै जगतां पतये पतये जगतां जगतां पतये नमो नमस्पतये पतये नमः नमः रुद्राय रुद्राय नमो नमो रुद्राय रुद्राय आददाविने रुद्राय रुद्राय आददाविने क्षेत्राणां क्षेत्राणामाददाविने आददाविने क्षेत्राणामाददाविने इत्याददाविने पतये पतये क्षेत्राणां क्षेत्राणां पतये पतये नमो नमस्पतये पतये नमः नमः सूताय सूताय नमो नमः सूताय सूताय हन्ताय हन्ताय सूताय सूताय हन्ताय हन्ताय वनानां हन्ताय हन्ताय वनानां पतये पतये वनानां पतये नमो नमस्पतये पतये नमः नमः रोहिताय रोहिताय नमो नमो रोहिताय स्थपतये स्थपतये रोहिताय रोहिताय स्थपतये वृक्षाणां वृक्षाणां स्थपतये स्थपतये वृक्षाणां पतये पतये वृक्षाणां वृक्षाणां पतये नमो नमस्पतये पतये नमः नमः मन्त्रिणे मन्त्रिणे नमो
नमो मन्त्रिणे वाणिकाय वाणिकाय मन्त्रिणे मन्त्रिणे वाणिकाय वाणिजाय कक्षाणां वाणिजाय कक्षाणां पतये पतये कक्षाणां पतये नमो नमस्पतये पतये नमः भुवन्तये नमो नमो भुवन्तये वारिवस्कृताय भुवन्तये वारिवस्कृताय औषधीनां वारिवस्कृताय औषधीनामेति वारिवः कृताय औषधीनां पतये औषधीनां पतये नमो नमस्पतये पतये नमः नमः उच्चैर्घोषाय नमो नमः उच्चैर्घोषाय क्रन्दयद उच्चैर्घोषाय क्रन्दयते घोषायेत्युच्चैः घोषाय क्रन्दयते पत्तीनां क्रन्दयते पत्तीनां क्रन्दयते पतये पत्तीनां पतये नमो नमस्पतये पतये नमः कृष्णवेदाय नमो नमः कृष्णवेदाय धावते कृष्णवेदाय धावते धावते सत्तनाकं धावते पतये सत्त्वनाकं सत्त्वनां पतये नमो नमस्पतये पतये नमः सामानाय नमो नमः सहमानाय व्याधिने सहमानाय व्याधिने व्याधिनीनां पतये व्याधिनीनां पतये नमो नमस्पतये पतये नमः ककुभाय नमो नमः ककुभाय निषङ्गिणे ककुभाय निषङ्गिणे पतये नमः निषङ्गिणे नमो नमो निषङ्गिणे संगिने तस्कराणां विशुधिमते तस्कराणां पतये तस्कराणां पतये नमो नमस्पतये पतये नमः वञ्चते नमो नमो वञ्चते परिवञ्चते स्तायूनां परिवञ्चते पतये स्तायूनां पतये नमो नमस्पतये पतये नमः निचेरवे नमो नमो निचेरवे परिचराय निचेरवे परिचराय रण्यानां परिचराय पतये रण्यानां पतये नमो नमस्पतये पतये नमः श्रृगाभ्यो नमो नमः श्रृगाभ्यः नमो नमस्पतये पतये नमः पतये नमो नमस्पतये पतये नमः नमो नमः उष्णीषणे गिरिचराय
गिरिधराय गिरिधराय कुलञ्चानायेति गिरिधराय कुलञ्चानां पतये पतये कुलञ्चानां पतये नमो नमस्पतये पतये नमः नमः नमो नमः ईशमध्यः भावेभ्यो
क्षुल्लकेभ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च नमो नमः ऋषिभ्यो नमो नमो ऋषिभ्यः संग्रहेतृभ्यः संग्रहेतृभ्यः क्षत्रुभ्यः क्षत्रुभ्यः संग्रहेतृभ्यः संग्रहेतृभ्यः संग्रहेतृभ्यश्च भ्यश्वभ्यो नमो नमः श्वभ्यः सर्वाय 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 पशुपतये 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 च पशुपतये नमश्च नमः ग्रीवाय नीलग्रीवाय नमो नमो नीलग्रीवाय ग्रीवाय नीलग्रीवाय नीलग्रीवाय च ग्रीवाय नीलग्रीवाय त्रिकण्ठाय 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 नमस्ते नमः कपर्दिने कपर्दिने नमो नमः कपर्दिने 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 युक्तकेशाय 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 दिव्युक्ताकेशाय नमस्ते नमः सहस्राक्षाय सहस्राक्षाय नमो नमः सहस्राक्षाय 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 शतधन्वने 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 नमश्च नमः गिरिशाय नमो नमः गिरिशाय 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 गिरिशाय
मेढुष्टमाय मेढुष्टमाय च मेढुष्टमायेति मेढुः तमाय देशमते जलेशमते सुजेषुमते च नमश्च नमः ह्रस्वाय ह्रस्वाय नमो नमः ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च वामनाय वामनाय च नमश्च नमः बृहते नमो नमः बृहते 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 च वर्षीयसे वर्षीयसे नमश्च नमः वृद्धाय वृद्धाय नमो नमः वृद्धाय वृद्धाय च संवृद्धने संवृद्धने च संवृद्धने संवृद्धने च संवृद्धने नमश्च नमः अग्र्याय अग्र्याय नमो नमो अग्र्याय क्रियाय च प्रथमाय प्रथमाय च प्रथमाय प्रथमाय च नमश्च नमः आशवे नमो नमः आशवे आशवे च राघव आशवे च जिराय जिराय च नमश्च नमः शीघ्रियाय शीघ्रियाय नमो नमः शीघ्रियाय शीघ्रियाय च शेभ्याय शेभ्याय च शेभ्याय शीभ्याय च नमो नमस्ते नमः ऊर्म्याय नमो नमः ऊर्म्याय ऊर्म्याय च गौर्म्याय च वस्मन्याय च वस्मन्याय नमो नमस्ते नमः स्रोतस्याय नमो नमः स्रोतस्याय स्रोतस्याय च द्वीप्याय च द्वीप्याय च ज्येष्ठाय नमो नमः ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमो नमश्च नमः पूर्वजाय नमो नमः पूर्वजाय बोध्वजाय च पूर्वजायेति पूर्वाजाय परजाय च परजाय च पराजाय नमो नमश्च नमः मध्यमाय नमो नमः मध्यमाय मध्यमाय च प्रगल्भाय च पगल्भाय च गल्भाय नमो नमश्च नमः जघन्याय नमो नमो जघन्याय घन्याय च मुद्ध्याय च नमो नमश्च नमः सौभ्याय नमो नमः सौभ्याय च सौभ्याय च सर्याय प्रतिसर्याय च प्रतिसर्याय प्रतिसर्याय च सर्यायेति प्रतिसर्याय नमो नमश्च नमः याम्याय नमो नमो याम्याय क्षेम्याय च क्षेम्याय क्षेम्याय च नमो नमश्च नमः भर्याय नमो नमः भर्याय खल्याय च नमो नमश्च नमः श्लोक्याय नमो नमः श्लोक्याय श्लोक्याय च वसान्याय च वसान्याय नमो नमश्च नमः वन्याय नमो नमो वन्याय कक्ष्याय च कक्ष्याय नमो नमश्च नमः श्रवाय नमो नमः श्रवाय श्रवाय च प्रतिश्रवाय च प्रतिश्रवाय प्रतिश्रवाय च नमो नमश्च नमः आशुषेणाय नमो नमः आशुषेणाय च चाशुषेणाय च चाशुरथाय च चाशुरथाय शूराय नमो नमः शूराय भिन्नमेव भिन्न
ताम्राय
अरुणाय च नमश्च नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय शङ्गाय च पशुपतये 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 च पशुपतये पशुपतये नमश्च नमः उग्राय उग्राय नमो नमः उग्राय योग्राय च भीमाय भीमाय च भीमाय भीमाय च नमो नमश्च नमः अग्रे वधाय नमो नमो अग्रे वधाय वधाय च अग्रे वधाय अग्रे वधाय च अग्रे वधायत्यग्रे वधाय वधाय दूरे वधाय च दूरे वधाय वधाय च दूरे वधाय दूरे वधाय च वधाय च दूरे वधाय नमश्च नमः हन्त्रे हन्त्रे नमो नमो हन्त्रे हन्त्रे च हनीयसे हनीयसे च हनीयसे हनीयसे च नमो नमश्च नमः वृक्षेभ्यो नमो नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यः नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः ताराय ताराय नमो नमस्ताराय ताराय नमो नमस्ताराय ताराय नमः शम्भवे शम्भवे नमो नमः शम्भवे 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 च शम्भवे मयो भवे मयो भवे च मयो भवे मयो भवे च इति मयः भवे नमश्च नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय शङ्कराय च शङ्करायति शङ्कराय मयस्कराय च मयस्कराय मयस्कराय च मयस्कराय मयस्कराय च करायेति मयः कराय नमो नमश्च नमः शिवाय नमो नमः शिवाय शिवाय च शिवाय शिवाय च शिवतराय च शिवतराय शिवतराय च शिवतराय शिवतराय च शिवतरायेति शिवाकराय नमो नमश्च नमः तीर्थ्याय नमो नमस्तीर्थ्याय तीर्थ्याय च तीर्थ्याय तीर्थ्याय च कूल्याय च कूल्याय कूल्याय च कूल्याय कूल्याय च नमो नमश्च नमः भाग्याय भाग्याय नमो नमः भाग्याय भाग्याय च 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 नमो नमश्च नमः प्रतरणाय नमो नमः प्रतरणाय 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 च प्रतरणाय उत्तरणाय च तरणाय नमश्च नमः भाग्याय भाग्याय नमो नमः भाग्याय भाग्याय च भाग्याय भाग्याय च भाग्यायेत्या भाग्याय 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 च भाग्याय भाग्याय च भाग्याय भाग्याय च भाग्यायेत्या भाग्याय नमो नमश्च नमः षष्ट्याय नमो नमः षष्ट्याय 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 च फेन्याय च फेन्याय फेन्याय च फेन्याय फेन्याय च नमो नमश्च नमः नमस्य गत्याय च गत्याय नमो नमस्य गत्याय गत्याय च प्रभाक्याय प्रभाक्याय च प्रभाक्याय प्रभाक्याय च प्रभाक्याय प्रभाक्याय च भाग्यायेति प्रभाक्याय हिरण्याय हिरण्याय नमो नमः हिरण्याय ऋण्याय च प्रभत्याय प्रभत्याय च प्रभत्याय प्रभत्याय च प्रभत्यायेति प्रभत्याय नमश्च नमः किमोषलाय किमोषलाय नमो नमः किमोषलाय गोशिलाय च क्षयणाय क्षयणाय च दक्षयणाय क्षयणाय च नमो नमश्च नमः कवर्तिने नमो नमः कवर्तिने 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 च पुलस्तये च पुलस्तये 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 च नमश्च नमः गोष्ठाय गोष्ठाय नमो नमो गोष्ठाय गोष्ठ्याय च गोष्ठ्याय च गोष्ठायेति गोष्ठाय गृह्याय च गृह्याय कृत्याय कृत्याय च नमश्च नमः तप्याय तप्याय नमो नमस्तप्याय च सत्याय गेह्याय गेह्याय च गेह्याय च नमो नमश्च नमः काट्याय नमो नमः
काट्याय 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 परेष्ठाय कक्वरेष्ठाय परेष्ठाय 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 मानवश्च नमः प्रदय्याय प्रदय्याय नमो नमः प्रदय्याय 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 वेश्याय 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 मानवश्च नमः सव्याय मागो सव्याय नमो नमः पागो सव्याय सव्याय जरवागो सव्याय वागो सव्याय रस्याय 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 नमः नमः शुष्क्याय शुष्क्याय नमो नमः शुष्क्याय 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 हरित्याय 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 मानवश्च नमः लोप्याय लोप्याय नमो नमो लोप्याय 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 नमश्च नमः ऊर्ध्याय लोप्याय नमो नमः ऊर्ध्याय लोप्याय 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 सोम्याय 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 मानवश्च नमः पर्ण्याय पर्ण्याय नमो नमः पर्ण्याय पन्याय पन्याय सत्याय वर्ण सत्याय वर्ण सत्याय सत्याय वर्ण सत्याय वर्ण सत्याय सत्याय वर्णाय सत्याय मानवश्च नमः गुरमाणाय गुरमाणाय नमो नमः गुरमाणाय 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 गुरमाणायेत्यपा गुरमाणाय भिक्षते सदा भिक्षते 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 नमो नमश्च नमः आखिलते नमो नमः आखिलते आखिलते तदाखिलते आखिलते प्रक्षिलते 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 प्राक्षिलते मानवश्च नमः कृकेभ्यो वावक्कृकेभ्यः देवानां देवानां किरिकेभ्यो देवानां हृदयेभ्यो हृदयेभ्यो देवानां देवानां हृदयेभ्यः हृदयेभ्यो हृदयेभ्यो नमः विक्षेणकेभ्यो विक्षेणकेभ्यो नमो नमः विक्षेणकेभ्यः क्षीणकेभ्यो नमो नमः विक्षीणकेभ्यो विक्षीणकेभ्यो नमः क्षेणकेभ्यः विसन्मत्केभ्यो नमो नमः विसन्मत्केभ्यः नमो नमः विसन्मत्केभ्यो विसन्मत्केभ्यो नमः विसन्मत्केभ्यः निर्हतेभ्यः निर्हतेभ्यो नमो नमः निर्हतेभ्यः निर्हतेभ्यो नमो नमः निर्हतेभ्यः निर्हतेभ्यो नमः निर्हतेभ्य इत्यादिः हतेभ्यः विभक्तेभ्यो नमो नमः विभक्तेभ्यः विभक्तेभ्य इत्यादिभक्तेभ्यः अन्धसो अन्धसो ग्रामे ग्रामे अन्धसः अन्धलस्पदे पदे अन्धसो अन्धलस्पदे दरिद्रपदे पदे दरिद्रते दरिद्रन्नीललोहित नीललोहित दरिद्रन्नीललोहित लोहिते नीला लोहिता येषां पुरुषाणां भेषां पुरुषाणां येषां पशूनां भेषां पशूनां शिवा शिवा धनो शिवा शिवा धनो शिवा भेषजे विश्वाह भेषजे शिवा शिवा विश्वाह भेषजे विश्वाह भेषजे विश्वाह भेषजे शिवा रुद्रस्य शिवा शिवा रुद्रस्य भेषजे भेषजे रुद्रस्य भेषजे दया भेषजे भेषजे दया रस्तया दयारः देवसे देवसे मृडमृड देवसे देवसे रुद्राय रुद्राय हेमाभिमागो रुद्राय तमसे तमसे रुद्राय रुद्राय तमसे
कमर्दिने कमर्दिने तमसे तमसे कमर्दिने क्षयद्वीराय क्षयद्वीराय कमर्दिने कमर्दिने क्षयद्वीराय क्षयद्वीराय प्रक्षयद्वीराय क्षयद्वीराय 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 भरामहे भरामहे प्रभरामहे मतिं मतिं भरामहे भरामहे मतिं मतिमेते भवे यथा यथा नः सर्वोषमसदा द्विपदे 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 चतुष्पदे चतुष्पदे द्विपदे द्विपदे चतुष्पदे द्विपदे विश्वं विश्वं चतुष्पदे चतुष्पदे विश्वं पुष्टं पुष्टं विश्वं विश्वं पुष्टं ग्रामे ग्रामे पुष्टं पुष्टं ग्रामे अस्मिन् अस्मिन् ग्रामे ग्रामे अस्मिन् अस्मिन् क्षयद्वीराय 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 नमसा नमसा क्षयद्वीराय क्षयद्वीराय नमसा क्षयद्वीराय विधेम विधेम नमसा नमसा विधेम प्रिया भाकरं भाकरं प्रिया प्रिया प्रिया
Greva
दिगन्धाः शर्वाः इति गन्धाः शर्वाः शर्वा अधः क्षमाचराः क्षमाचरा अधोधः क्षमाचरा नीलग्रीवाश्च दिगन्धाश्च दिगन्धा नीलग्रीवा नीलग्रीवाश्च दिगन्धाः नीलग्रीवा इति नीलग्रीवाः दिवन्दिवकोश दिगन्धाश्च दिगन्धादिवम् रुद्रादिवन्दिवको रुद्रा उपश्रिता उपश्रिता रुद्रा रुद्रा उपश्रिता उपश्रिता इत्युपश्रिताः वृक्षेषु वृक्षेषु ये ये वृक्षेषु तस्मिञ्जराः तस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा नीलग्रीवा नीलग्रीवा सस्मिञ्जरा सस्मिञ्जरा नीलग्रीवा नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा नीलग्रीवा विलोहिता नीलग्रीवा इति नीलग्रीवा विलोहिता इति विलोहिताः भूतानां भूतानां ये ये भूतानां भूतानामधिपतयो भूतानां भूतानामधिपतयः विशिखासो विशिखासो धिपतयो धिपतयो विशिखासो विशिखासः कबद्दिनो विशिखासो विशिखासः कबद्दिनः कबद्दिन इति कबद्दिनः विविध्यन्ति विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति विविध्यन्ति पात्रेषु पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु विविध्यन्तीति विविध्यन्ति पात्रेषु पिबतः पिबतः पात्रेषु पात्रेषु पिबतः जनान् जनान् पिबतः पिबतो जनान् पथरक्षयः पथां पथां पथरक्षयः रक्षय ऐलभृदा ऐलभृदा पथरक्षय पथरक्षय ऐलभृदा रक्षय इति पथे रक्षयः यज्ञदा यज्ञदा ऐलभृदा ऐलभृदा यज्ञदा यव्यथः देवतानि देवतानि ये ये देवतानि देवतानि प्रचरन्ति प्रचरन्ति देवतानि देवतानि प्रचरन्ति सृगावन्तः सृगावन्तः प्रचरन्ति प्रचरन्ति सृगावन्तः प्रचरन्ति प्राचरन्ति सृगावन्तो निषङ्गिनो निषङ्गिनः सृगावन्तः सृगावन्तो निषङ्गिनः सृगावन्त इति सृगावन्तः सङ्गिनः एतावन्तो ये एतावन्तः एतावन्तश्च जैतावन्त एतावन्तश्च भोयागोषश्च च भोयागोषः भोयागोधश्च भोयागोधो भोयागोधश्च विषश्च च विषः रुद्रा रुद्रादिशो दिशो रुद्रा विदस्थिरे विदस्थिरे रुद्रा रुद्रा विदस्थिरे सहस्रयोजने सहस्रयोजने देशान् देशानो सहस्रयोजने सहस्रयोजने भावसहस्रयोजने सहस्रयोजने वा सहस्रयोजनैः सहस्रायोजने धन्वानि धन्वान्यभावधन्वानि तन्मसि तन्मसि तन्वानि तन्वानि तन्मसि धन्मसेति धन्मसे नमो रुद्रेभ्यो रुद्रेभ्यो नमो नमो रुद्रेभ्यः रुद्रेभ्यो ये ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्यां पृथिव्यां ये पृथिव्यां ये पृथिव्यां पृथिव्यां ये अन्तरिक्षे अन्तरिक्षे ये अन्तरिक्षे अन्तरिक्षे ये अन्तरिक्षे अन्तरिक्षे ये दिवि दिवि ये दिवि येषां येषां दिवि दिवि येषां येषामन्नमन्न येषामन्नम् अन्नं वातो वातो अन्नं वातः वर्षं वर्षं वातो वातो वर्षं वर्षमिषवो वर्षं वर्षमिषवः वैषवस्तेभ्यः तेभ्यो दश प्राजेर्दशदश प्राजे प्राजेर्दश दक्षिणा दक्षिणा दशदश दक्षिणा दक्षिणादश प्रदेशेर्दशदश प्रदेशे प्रदेशेर्दश